सो तत्र प्रथम श्लोकं विद्या भगिनी भवती वदति वा? पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। सम्यक्। तत्र द्वितीयं श्लोकं शिवमहोदय संस्कृतस्य प्रसाराय। म्यूट् मध्ये अस्ति महोदय, अनम्यूट् करोतु। संस्कृतस्य प्रसाराय नैजं सर्वं ददामि अहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। सम्यक्। किञ्चित् मन्दं वदतु। अग्रे इदानीं न चिन्ता नास्ति। तत्र सबिहा भगिनी तृतीयं श्लोकं संस्कृतस्य कृते जीवन। संस्कृतस्य कृते जीवन संस्कृतस्य कृते यजन आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। दिनेश महोदय चतुर्थं श्लोकम्। हिंदू धर्मं समाजं च पवित्रां संस्कृतं संरक्षणं कुर्याम विश्वं शान्ति समन्वितं। सम्यक्। विश्वं शान्ति समन्वितं। सम्यक्। तर्हि तत्र प्रथमं तु दीपावली कथम् आसीत् भवतां गृहेषु? सम्यक् सर्वे इष्टवन्तः? सम्यक् जनाः आगतवन्तः? आम् अथवा न? न महोदय। न। ओ अस्तु। भवन्तः कुत्रचित् गतवन्तः वा? आम्। सम्यक्, उत्तमं। तत्र दीपावली नाम यथा वयं जानीमः, सामान्यतया अस्माकं सर्वेषु गृहेषु सन्तोषस्य समयः। जनाः आगच्छन्ति, वयं गच्छामः, बहु खाद्यानि भवन्ति। गतसप्ताहे हितेश महोदय दर्शयति स्म किल स्नाक्स्। एतत् पक्वमन्तः तत् पक्वमन्तः सर्वं कदाचित् नूतन एक्स्पेरिमेंट भवति। तदा गुजराती मधुरं मम पत्नी पचितवती। पक्ववती वा? पक्ववती। सम्यक् सम्यक्, उत्तमं। तर्हि तत्र गतसप्ताहे यदा वयं समापितवन्तः, अहम् उक्तवान् आसं मनसा सततं तत्र गीतमस्ति, तद् गीतं स्वीकुर्मः। तत्र अनियर् रूपं तत्र अस्ति, तद् स्वीकृत्य वयं तव्यत् परिवर्तनं प्रथमं तद् न गतसप्ताहे तत्पूर्वतनसप्ताहे एव अहं सूचितवान् आसम्। परन्तु अहम् उक्तवान् आसं ततः वयं तत्र विधिलिङ्ग् रूपं तत्र योजयामः कर्मणि अथवा भावे वा। ततः तत्र कर्तरि प्रयोगे तस्य परिवर्तनं कुर्मः। अनन्तरं विधिलिङ्ग् कर्तरीतः लट् कर्तरि लट् लकारे वर्तमानकाले वाक्यं कथं भवति, ततः कर्मणि अथवा भावे लट् लकारे वाक्यं कथं भवति इति, एवं फुल् सर्कल्। तद् पूर्वतनसप्ताहे तथैव कृतवन्तः, रिवर्स् आर्डर् कृतवन्तः। रिवर्स् आर्डर् नाम फार्वर्ड् गेर् कृतवन्तः। गतसप्ताहे रिवर्स् गेर् उक्तवान् आसम्। फार्वर्ड् गेर् इत्युक्ते किं? लट् लकारे एकं वाक्यम्, उदाहरणं बालकः पुस्तकं पठति। अहम् उक्तवान् तत् स्वीकृत्य तत्र प्रयोगपरिवर्तनं कुर्वन्तु इति। बालकेन पुस्तकं पठ्यते इति भवति। अनन्तरं लट् लकारे अस्ति तद् वाक्यं, तत्र लकारपरिवर्तनं विधिलिङ्ग् तत्र वाक्यपरिवर्तनं कुर्मः। इत्युक्ते बालकः पुस्तकं पठति, बालकः पुस्तकं पठेत् इति भवति। अनन्तरं वयं तदेव वाक्यं स्वीकुर्मः, कर्मणि तत्र परिवर्तनं कुर्मः, विधिलिङ्ग्।
बालकः पुस्तकं पठेत्, बालकेन पुस्तकं पठ्येत पठ्येत। पठ्येत। पठ्यते अस्ति, आ ए रिवर्स् भवति, अत्र पठ्येत इति भवति। अनन्तरम् अहम् उक्तवान् आसम् तत्र पठ्येत इति अस्ति कर्मणि, तत् स्वीकुर्मः, तत् स्थाने तव्यत् अनियर् योजयामः इति। बालकेन पुस्तकं पठितव्यं पठितव्यम् अथवा पठनीयम् इति। पठनीयम्। पुस्तकमिति नपुंसकलिङ्गशब्दः। पुस्तकस्थाने ग्रन्थ इति शब्दस्य रूपं भवति चेत् बालकेन ग्रन्थः पठनीयः पठनीया अथवा क्षम्यतां, पठनीयः, ग्रन्थः पठनीयः अथवा पठितव्यः। तत्रैव उदाहरणं भगवद्गीता इति उदाहरणं, तत्र आकारान्त स्त्रीलिङ्गशब्दः अस्ति इति चिन्तयामः। तत्र किं वदामः? पठनीया बालकेन भगवद्गीता पठितव्या इति भवति। सो तद् गतसप्ताहे इत्युक्ते नवम्बर् 8 वा, तदा नवम्बर् 8 वा नवम्बर् 1 वा, न स्मरामि कदा इति। गतवर्गे नवम्बर् 8, नवम्बर् 1 वर्गे तथा आसीत्। नवम्बर् 8 वर्गे एतद् गीतं स्वीकुर्मः। अनियर् अस्ति, अनियर्थः तव्यत्, तव्यतः विधिलिङ्ग् कर्मणि अथवा भावे, ततः कर्तरि विधिलिङ्ग्, ततः लट् कर्तरि कर्मणि, लट् कर्मणि अथवा भावे, तथा फुल् सर्कल् इति उक्तवान् आसम्। कृतवन्तः वा? आम् आम्। अस्तु, न कृतवन्तः कुर्वन्तु। अनन्तरम् अहं तदपि उक्तवान् आसम्, प्रथमं वदन्तु अनन्तरं लिखन्तु इति। प्रथमं लिखन्ति चेत् मीन् सम्यक् एव, परन्तु तेन अधिकः लाभः न भवति। प्रथमं वदन्ति अनन्तरं लिखन्ति सम्यक् भवति। प्रथमं लेखनं मास्तु, प्रथमं चिन्तयन्तु, वदन्तु, यद् आगच्छति तद् वदन्तु, अस्तु वा? दोषः भवतु चिन्ता नास्ति, अनन्तरं यदा लिखन्ति ओ डजन्ट् लुक् गुड्, लेट् मी चेक् इति भवन्तः पुस्तकं पश्यन्ति, कोशं पश्यन्ति, अनन्तरं परिवर्तनं कुर्वन्ति, तद् चिन्ता नास्ति। परन्तु यावश्यक्यते तावत् भवन्तः किं कुर्वन्तु, चिन्तयन्तु, यद् मनसि आगच्छति तद् वदन्तु, अस्तु वा? इन्हिबिशन् मास्तु, तद् सः अभ्यासः भवतु। गच्छता कालेन भवन्तः अपि ओ एवमेव भवति रूपम् इति सम्यक् जानन्ति, तथा कुर्वन्ति, अस्तु वा? सर्वदा तत् कुर्वन्तु भवन्तः। प्रथमं नूतनं किमपि भवति चेत् प्रथमं मुखेन वदन्तु, अनन्तरमेव लेखनम् इत्यादिकं। मीन् कदाचित् प्रथमं लेखनीयं भवति। उदाहरणं वयं पत्रं लिखामः, तत्र तु तदा तु पत्रं न वदामः, इत्युक्ते यत् किमपि लेखनीयं भवति उक्त्वा न लिखामः। प्रथमं लिखामः, लिखन्तः एव तत्र परिवर्तनानि कुर्मः। सः तत्र भिन्नः, तद् भिन्नं। परन्तु वर्गस्य असैन्मेण्ट् अथवा गृहपाठः इत्यादिकं भवति चेत् प्रथमं यावश्यक्यते तावत् वदामः, अनन्तरं लिखामः, अस्तु? अस्तु, तर्हि अग्रे सरामः। अद्य भवतां शिक्षकः पवन् महोदयः दूरवाणीं कृतवान् आसीत्। सः सूचितवान्, अहं भारतात् आगतवान् अस्मि, यदा कदापि वर्गस्य अनुवर्तनं करोमि, अद्य भवान् एव पाठयतु अग्रिमसप्ताहात् इति। तदेव प्रायः अग्रिमसप्ताहात् सः एव पाठयेत्। प्रायः भवतां कृते रिलीफ् भवेत् गोविन्दात्। तर्हि तत्र तदेव पश्यामः अद्य किं पठामः इति, तदनुगुणम् अहं तं सूचयामि। अग्रिमसप्ताहे अहमेव अनुवर्तयामि वा सः अनुवर्तयति वा।
इदानीं तु एतावत्पर्यन्तं वयं तत्र पुनः एकवारं तत्र तदस्ति शैन् एतत् करोमि एतदस्ति सो द्रष्टुं शक्नुवन्ति वा? आम् आं महोदय अस्तु तत्र एतावत्पर्यन्तं आरम्भिक तत्र वर्गत्रये सामान्यतया वयं किं पठामः तद् सर्वं समापितवन्तः वयं इत्युक्ते समापितवन्तः इत्युक्ते इतोपि प्रायः अभ्यासः आवश्यकः परन्तु यथा अहम् उक्तवान् भवन्तः गृहपाठरूपेण इदानीं चतुर्थघण्टाद्वयम् इति अस्ति तत्र परस्मैपदीनां शत्रुप्रत्ययः इति अस्ति आत्मनेपदीनां शानच् प्रत्ययः इति तद् अनन्तरं विशेषणत्वेन शत्रुशानचोः सप्तसु विभक्तिषु प्रयोगः इति तथैव तवतु इति कश्चित् प्रत्ययः तद् वयं जानीमः एव गतवान् गतवती गतवत् इति तवतु प्रत्ययान्तपदानां सप्तसु विभक्तिषु प्रयोगः इति तद् अस्मिन् सप्ताहे वयं किञ्चित् पठामः महोदय पेज् नम्बर् किं महोदय तादृश चिन्ता मास्तु वदामि पेज् नम्बर् इदानीम् आवश्यकं केवलं श्रवणम् इदानीं पेज् नम्बर् यदा आवश्यकं वदामि अहं एतत्तु तत्तु पेज् नम्बर् नास्ति यत् अहं दर्शितवान् तद् केवलं शिक्षकस्य कृते एव अस्माकं चीट् शीट् अस्ति अहम् अस्माकं चीट् शीट् दर्शितवान् तत्र सो तर्हि इदानीं तु वयं तत्र अहम् उक्तवान् पूर्वं कृत् प्रत्ययाः इति सन्ति इति उक्तवान् सो कृत् प्रत्ययाः सामान्यतया तत्र वयं जानीमः नामपदं क्रियापदम् इति तत्र पदविभजनं यदा भवति नामपदम् इति भवति क्रियापदं भवति इति नामपदम् इत्युक्ते तत्र मूलं भवति प्रातिपदिकम् अथवा शब्दः इति क्रियापदानि सन्ति तेषां मूलं धातुः धातुः भवति तदनन्तरं तत्र तिङ् इति कश्चित् प्रत्ययः आगच्छति तस्मिन् विषये अनन्तरं वयं पठामः तेन एव पठति अपठत् पठेत् पठिष्यति पठतु एवं रूपाणि भवन्ति तत्र भिन्न तिङ् प्रत्ययः तत्र गच्छन्ति पठ इति धातुः तिङ् इति कश्चित् प्रत्ययः क्रियापदं भवति तथैव नामपदं राम इति प्रातिपदिकं तत्र प्रतिविभक्ति प्रतिवचनं तदनुगुणं कश्चित् प्रत्ययः तत्र गच्छति तेन रामः रामौ रामाः रामं रामौ रामान् रामे रामयोः रामेषु हे राम हे रामौ हे रामाः इति भिन्नानि रूपाणि भवन्ति न केवलं रामशब्दस्य तथैव यः कोऽपि शब्दः भवति तस्य शब्दस्य उदाहरणं सीता शब्दः सीता सीता सीते सीताः सीतया सीताभ्यां सीताभिः तृतीया विभक्तिरूपाणि तथा यः कोऽपि शब्दः भवति तथैव तत्र किं भवति प्रतिविभक्ति प्रतिवचनं तत्र विभक्तयः सप्त सन्ति प्रथमा द्वितीया तृतीया इति वचनानि त्रीणि सन्ति एकवचनं द्विवचनं बहुवचनं 7 times 3 एकविंशतिः सुप्रत्ययः सन्ति विभक्ति वचनानुसारम् एकः प्रत्ययः तत्र गच्छति तदनुगुणं रूपं भवति अस्तु वा एतदेव तत्र व्याकरणानुसारं भवति नामपदम् इत्युक्ते तत्र प्रातिपदिकं मूलं तत्र कश्चित् प्रत्ययः आगच्छति तेन नामपदं भवति क्रियापदम् इत्युक्ते धातुः अनन्तरं कश्चित् प्रत्ययः तिङ् प्रत्ययः इति वदामः तदनुगुणं क्रियापदानि भवन्ति दशसु लकारेषु त्रिषु पुरुषेषु प्रथमपुरुषे मध्यमपुरुषे उत्तमपुरुषे त्रिषु वचनेषु एकवचने द्विवचने बहुवचने तत्रापि न केवलं तद् कर्तरि
कर्मणि अथवा कर्तरि भावे इति अपि भवति, एवं रूपाणि भवन्ति। परन्तु कदाचित् कदाचित् न, यथा भवति किं वदामि, यदा वयम् इच्छामः तदा धातुः अनन्तरं तिङ् प्रत्ययं न योजयामः, अन्यत् कमपि प्रत्ययं योजयामः। इत्युक्ते योजयामः इत्युक्ते तथा रूपाणि सन्ति, वयं व्याकरणानुसारं तथा वदामः। सः प्रत्ययः भवति चेत् तदेव सः एव कृत् प्रत्ययः इति। सः प्रत्ययः भवति चेत् धातुः क्रियापदं न भवति, नामपदं भवति। क्रियापदस्य अर्थं ददाति परन्तु क्रियापदं न भवति। कृदन्तरूपं कृत् प्रत्ययः इत्युक्ते सः एव अर्थः। धातुः अस्ति, धातोः अनन्तरम् आगच्छति परन्तु क्रियापदं न भवति, नामपदं भवति। परन्तु धातुः अस्ति, धातुः तत्र अस्ति, धातोः एव तत्र अर्थं ददाति किल, क्रियायाः अर्थम्। उदाहरणं गम् इति धातुः, गम् इति धातुः इदानीम् अहं गच्छामि, गतिक्रियां सूचयति गम् इति धातुः। सो गोविन्दः गतवान् इत्युक्ते गोविन्दः एकत्र आसीत्, ततः अन्यत्र पादाभ्यां वा अथवा चतुष्पादेन वा सः गतवान् इति अर्थः। अस्तु वा? सो इत्युक्ते धातुः तत्र अस्ति एव किल, गतवान् इति पदं नामपदं, परन्तु तत्र गम् इति धातुः अस्ति, तदर्थमेव गतिक्रियां सूचयति। तथैव पठितवान् इत्युक्ते पठनं करोति इति अर्थः। तत्र पठितवान् इत्युक्ते पठनं कृतवान् इति। सो पठनक्रिया तत्र अभवत् इत्युक्ते तेन सा क्रिया कृता, अर्थं ददाति परन्तु क्रियापदं नास्ति। किमर्थं क्रियापदं नास्ति? नामपदम् अस्ति इति कृत्वा। नामपदम् अस्ति तदर्थमेव किं भवति? विरूपाणि भवति, विभक्तिरूपाणि भवन्ति, तदेव। अस्तु वा? सो एवं तत्र कृत् प्रत्ययः इति वदामः। वयं तु अनेकान् कृत् प्रत्ययान् जानीमः एव। L1 स्तरे एव अस्माकं क्रियापदकोष्टकम् अस्ति, पेज् 5 and 6। तत्र प्रथमं पठति अस्ति, अनन्तरं लोट् लकारः पठतु अस्ति, अनन्तरं तृतीयस्तम्भः अस्ति पठितवान् पठितवती इति। तद् तवतु प्रत्ययः, कृत् प्रत्ययः अस्ति कश्चित्। भूतकाले तवतु इति, भूतकाले तवतु इति कृत् प्रत्ययः। कृत् इति जेनरिक् नेम् तत्र। तत्र अस्माकं इदानीं दीपावली पर्वकाले मधुराणि वयं पक्ववन्तः। सो मधुराणि इति जेनरिक् टर्म्। तत्र मैसूर् पाक् भवति, गुजराती किं भवति महोदय, हितेश महोदय? गोड पापड़ी। मधुरं किल, मधुरं तथा एवं प्रायः तेलुगु जनाः अन्यत् किमपि तत्र पचन्ति, उत्तरभारतीयः अन्यत् किमपि पचन्ति, एवं, परन्तु सर्वं मधुराणि इति तत्र भवति। तथा कृत् प्रत्ययाः इति मधुराणि इव। तत्र तवतु मैसूर् पाक् अथवा तुमुन्, तुमुनन्तं गन्तुं, तुमुन्, जिलेबी, गत्वा, त्वा इति, जामून्, किमपि तथा। सो तथा भिन्नाः कृत् प्रत्ययाः तत्र भवन्ति। अस्तु? तत्र वयं प्रथमस्तरे एवं त्रीणि न चत्वारि ज्ञातवन्तः। चत्वारि कानि? तवतु, गतवान्, गतवती इत्यादिकं। गन्तुं, तुमुन् ज्ञातवन्तः। गत्वा ज्ञातवन्तः, क्त्वा इति। आगत्य, आ इति उपसर्गः भवति चेत् लेप् लेप्। एवं वयं चतुरः कृत् प्रत्ययान् ज्ञातवन्तः। प्राथमिकस्तरे एव वयं पठितवन्तः, परन्तु तदा तु न ज्ञातवन्तः,
कृत् प्रत्ययः अस्ति इति तद् ज्ञातवन्तः अस्तु वा अनन्तरं द्वितीयवर्गम् आगतवन्तः तत्र कदाचित् गतः इति रामः वनं गतः तथा प्रायः कुत्रचित् उदाहरणरूपेण पठितवन्तः परन्तु तत्र कृत् प्रत्ययः अस्ति इत्यादिकं न पठितवन्तः तत्र त इति प्रत्ययः एकरीत्या गतवान् तत्र तवतु अस्ति किल तत्र प्रथम सिलेबल् अस्ति किल त तदेव गतः तत्र भवति सो त तवतु लिटिल बिट सिमिलर इन वन वेज सो परन्तु गतवान् इति अथवा पठितवान् इति तत्र तु कर्तरी प्रयोगे भवति सामान्यतया त इति कर्मणि अथवा भावे प्रयोगे भवति अस्तु वा भेदः तथा तत्रापि अपवादः भवति परन्तु अपवादविषये इदानीं न चिन्तयामः अनन्तरं पठामः इदानीं तु अस्मिन् स्तरे तद् आवश्यकं सो तवतु इति कर्तरी प्रयोगे त इत्युक्ते वतु नास्ति त इत्येव भवति प्रत्ययः कृत् प्रत्ययः सः प्रत्ययः सामान्यतया कर्मणि भावे अस्तु वा अनन्तरं तत्र तव्यतनीयर् वयम् अस्मिन् वर्गे पठितवन्तः तदपि कृत् प्रत्ययः तत्र तु कर्मणि भावे एव भवति यथा त भवति तथा तव्यत् अनियर् द्वयमपि भवति तत्र तु तव्यत् ईक्वल्स् अनियर् तत्र समान अर्थः यथा तत्र त्वा अण्डं लप् अस्ति किल एकरीत्या समानम् एव अर्थं तत्र भवति त्वान्तं लबन्तं केवलम् उपसर्गः अस्ति इति कृत्वा लबन्तम् उपसर्गः न भवति चेत् त्वान्तं तथा तव्यत् अनियर् अथा पूर्वम् अन्यत् किमपि वयं पठितवन्तः किल चित् चना इति भिन्न प्रकारेण प्रत्ययः भवति तत्रापि समान अर्थः किल कदाचित् कदाचन समान अर्थः तथा तव्यत् अनियरपि समान अर्थम् एव ददतः द्वौपि प्रत्ययद्वयमपि तथैव इदानीं नूतनप्रत्ययद्वयं पठामः इदानीं प्राथमिकस्तरे प्रत्यय चतुष्टयं तवतु तुमुन् त्वा लप् पठितवन्तः अनन्तरं द्वितीयस्तरे अथवा भाषा प्रवेश प्रथमस्तरसमये वयं तत्र त प्रयोगं कृतवन्तः उदाहरणं बालकेन ग्रन्थः पठितः तथा किमपि प्रायः परन्तु न अवगतवन्तः तद् त पठितवन्तः अस्मिन् वर्गे तव्यत् अनियर् पठितवन्तः तव्यत् अनियर् एकरीत्या प्राथमिकस्तरे अपि पठितवन्तः गीतरूपेण मनसा सततं परन्तु तद् न ज्ञातवन्तः तत् पठितवन्तः अनन्तरम् इदानीं नूतनतया अद्य समयः अस्ति चेत् शत्रुप्रत्ययः शानच् प्रत्ययः इति द्वयं पठामः शत्रु अनन्तरं शानच् इति सो तत्र शत्रु शानच् समानम् एकरीत्या परन्तु यथा चिच्चन समानम् एकरीत्या तव्यतनीयर् समानम् एकरीत्या त्वा लेप् एकरीत्या समानं परन्तु किञ्चित् भिन्नप्रकारेण भवति अर्थविषये इत्युक्ते कः अर्थः समानः इति तस्मिन् अर्थे वदामि अहं शत्रुशानच् तथैव परन्तु शत्रुप्रत्ययः केवलं परस्मैपदी धातूनामेव भवति उदाहरणं गच्छति पश्यति पिबति पठति अत्र एतेषां क्रियापदानां धातवः ये सन्ति गम् इति धातुः पठ इति धातुः दृशिर् इति धातुः पा इति धातुः एतेषां धातूनां एते धातवः परस्मैपदी धातवः तेषां रूपाणि पठति पठतः पठन्ति इति एव भवन्ति एतेषां धातूनां कृते एव शत्रुप्रत्ययः भवति
अनन्तरम् अन्य धातवः सन्ति किल शोभते क्रियापदानि शोभते राजते वन्दते वर्धते तत्र आत्मनेपदी आत्मनेपदी धातवः सन्ति आत्मनेपदी धातूनां कृते शानिच् प्रत्ययः द कौण्टर् पार्ट् तावदेव अस्तु वा तत्र पदानुगुणं तत्र शत्रुप्रत्ययः परस्मैपदीनां शानिच् प्रत्ययः आत्मनेपदीनां भवति अस्तु वा इदानीं तत्र शत्रु इति प्रत्ययः लिखन्तु शत्रु श तकारः त ता ति ती तु तु तृ हा तद् तद् सा तद् तद् गुणिताक्षरं लिखन्तु शत्रु इत्युक्ते तकारः रकारः उकारः न त ता ति ती तु तु तृ इति भवति किल त ऋ तद् शत्रु इति हा शत्रु इति प्रत्ययः कति अक्षराणि सन्ति त्रीणि अकारः चत्वारः अकारः विकारः पुनः वदतु शकारः अकारः कारः तकारः ऋकारः ऋकारः हाँ चत्वारि अक्षराणि त्रीणि न त्रीणि इति वदन्ति चेत् पायिण्ट्स् नास्ति चत्वारि अक्षराणि अहम् उक्तवान् प्रत्यक्षरं गणनीयं शत्रु इत्यत्र चत्वारि अक्षराणि सन्ति शकारः अकारः तकारः ऋकारः इदानीं तत्र किं भवति अहं पूर्वं कदाचित् उक्तवान् कश्चित् प्रत्ययः भवति प्रत्यये पैकिंग मेटीरियल भवति इति उक्तवान् आरम्भे अन्ते च कदाचित् यथा ऐफोन् उदाहरणं दत्तवान् ऐफोन् आनयामः ऐफोन् तस्य प्रयोगं कुर्मः पैकिंग मेटीरियल भवति तद् रीसैकल् मध्ये योजयामः निष्कासयामः तथा शत्रुप्रत्ययः इति अस्ति तत्र आरम्भे शकारः अस्ति किल शकारः सः शकारः पैकिंग मेटीरियल गच्छति अन्ते अ आ इ ई उ उ ऋ इति अस्ति किल तदपि पैकिंग मेटीरियल तदपि गच्छति शकारः गच्छति आरम्भिकशकारः अन्तिमः ऋकारः गच्छति अवशिष्टं किम् कारः तकारः अत् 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 इति भवति तावदेव अत् इति तदेव योजयति सो गम् इति धातुः अत् इति गच्छति गच्छत् इति भवति तत्र अस्तु वा गच्छत् इति रूपं भवति यथा भवत् तकारान्तः पुल्लिङ्गः भवत् शब्दः भवान् भवन्तौ भवन्तः तथा गच्छत् गच्छन् किञ्चित् भिन्नम् अत्र गच्छत् गच्छन् गच्छन्तौ गच्छन्तः इति भवति तावदेव रूपाणि गच्छन् तो तत्र किं भवति गोविन्दः गच्छति गोविन्दः गच्छन् अस्ति गोविन्दः गच्छति इत्युक्ते इदानीं वर्तमानकाले सः गच्छति इति अर्थः गोविन्दः गच्छन् अस्ति इत्युक्ते गोविन्दः गच्छन् वदति गोविन्दः वदति गोविन्दः गच्छन् वदति न केवलं गच्छति गमनसमये किं करोति सः तूष्णीमा तिष्ठति वदति गच्छन् वदति गोविन्दः आगच्छन् हसति अस्तु वा गच्छन् तदेव गच्छन् इति इत्युक्ते सा क्रिया प्रवर्तते इति इतोपि तथा अस्तु वा गच्छत् गच्छन् इति पुल्लिङ्गे इदानीं स्त्रीलिङ्गे अनन्तरं चिन्तयामः तो तत्र किं करणीयम् इदानीं भवन्तः किं कुर्वन्तु क्रियापदकोष्ठकमस्ति वा अस्माकं L1 हैण्डौट् पेज् 5 इदानीं मनसि यद् आगच्छति तद् वदन्तु अस्तु वा दोषः भवति चेदपि चिन्ता न करणीया अहमस्मि दोषः भवति चेत्
इत्युक्ते अहमपि कदाचित् न जानामि। उदाहरणं गतसप्ताहे इतोपि अहं तत्र न उक्तवान् वर्तते इति क्रियापदं तत्र तस्य कर्मणि भावे रूपं कथं भवति इति सम्यक् रीत्या न उक्तवान्। अहं वदामि अनन्तरम्। इत्युक्ते अहमपि न जानामि कदाचित्, परन्तु प्रयत्नं कुर्मः, अस्तु वा? सो एवं कुर्वन्तु। भवन्तः किं कुर्वन्तु, तत्र पेज् 5 मध्ये कालम् 1 पठति लट् लकारे रूपं किं, तत्र शत्रुप्रत्ययं योजयामश्चेत् रूपं किं भवति तद् वक्तव्यम्, अस्तु वा? अस्तु वा? शिवमहोदय आरम्भं करोतु। पठति, अहम् उक्तवान् गच्छति गच्छन्, पठति पठन् पठन्। चक्रमहोदय द्वितीयं। क्रीडति क्रीडन् क्रीडन्तौ क्रीडन्तः नो क्रीडन् ओके अस्तु केवलं क्रीडन् प्रथमाविभक्तौ एकवचनान्तरूपं। सरणीकर महोदय। लिखति लिखन् न तत्र भवति किल पेज् 5 भवान् L1 हैण्डौट् मध्ये पेज् 5 पेज् 5 पश्यतु। भवति अस्तु, चिन्ता मास्तु। देवेशीष भवति भवन् भवन्। शैलश्री भगिनी। अस्ति अस्ति नो सन् इति भवति। सन् इति भवति। सन् सन्तौ सन्तः इति भवति। सन् इति भवति। अस्ति सन्, तत्र तु रूपं सत् इति भवति। इदानीं किं कुर्मः वयं, क्रियापदं वदामः, शत्रुप्रत्ययान्त शब्दं वदामः। शब्दं नाम गच्छति, गच्छत् इति शब्दः, गच्छन् इति रूपं, तथा वदामः, अस्तु वा? गच्छन् इति पुल्लिङ्गे प्रथमाविभक्तौ एकवचने रूपं। त्रयमपि वदामः। गच्छति, गच्छत्, गच्छन् इति वदामः, अस्तु वा? ज्योति भगिनी। लिखति लिखन् लिखत् लिखन्। लिखत् इति शब्दः, तत्र तकारान्तः पुल्लिङ्गः लिखत् शब्दः इति भवति, अस्तु वा? हितेश महोदय। खादति खादत् खादन् खादन्। दिनेश महोदय। मिलति मिलत् मिलन् मिलन्। विमला भगिनी। पिबति पिबत् पिबन्। सम्यक्। सबिहा भगिनी। हसति हसत् हसन्। हसत् हसन्, सम्यक्। विद्या भगिनी। निन्दति निन्दत् निन्दन्। सम्यक्। चंदा भगिनी। धावति धावन् धावत् धावन्। धावन्, सम्यक्। कृष्ण महोदय। नयति नयत् नयन्। सम्यक्। शिव महोदय पुनः। नयति अभवत्, अनन्तरं आनयति इति क्रियापदं तत्र। आनयति आनयत् आनयन्। आनयन्। चक्रमहोदय। पतति अहं न कृतवान्। पतति पतत् पतन्। पतति पतत् पतन्, सम्यक्। सारणीकर महोदय। Just one minute. So Shiva Mahodaya, Sarnikar Mahodaya, both of you have the L1 handout in front of you. I am pulling. Page 5. Keep on telling. Just because you're in L4 doesn't mean that you should forget L1 handout. We'll come back to it all the time. Abhyasa Pustakam, Abhyasa Darshini, Bhasha Pravesha, Prathama Bhagah, अथवा
गीतासोपानस्य प्रथमभागः, अनन्तरं 12 पेज् L1 हैण्डौट्, अनन्तरम् एनी हैण्डौट् न जानामि, तत्र द्वितीयस्तरे यद् दत्तवन्तः तद् तृतीयस्तरे यद् दत्तवन्तः सर्वम् एकत्र भवन्तु, अस्तु वा? सारणिकर महोदय, आनयति आनयति न पतति अभवत्, अनन्तरं पतति, नयति, आनयति, नृत्यति, पश्यति, पश्यति, पश्यत, पश्य, भवान् उक्तवान् नृत्यति वा? नृत्यति अस्ति वा तत्र? नृत्यति, नृत्यत, नृत्यन्, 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 नृत्यति अस्ति वा? L1 हैण्डौट् मध्ये नास्ति, L1 हैण्डौट् मध्ये नास्ति। वदति प्रायः भवान् तु पुरातनं किमपि पश्यन् अस्ति भवान्, सारणिकर्जी। देवशेष आं महोदय। स्मरति, वदति, वदत्, वदन्। वदति, वदत्, वदन्। शैलश्री भगिनी। स्मरति, स्मरन्, स्मरति, स्मरत्, स्मरन्। स्मरन् इति अभवत्, अस्तु वा? इदानीं वयं किं कृतवन्तः, तत्र रूपाणि उक्तवन्तः। इदानीं किं करणीयम् इत्युक्ते अग्रे सरामः, स्मरति अनन्तरमेव कुर्मः। ज्योति भगिनी वदति इदानीं, परन्तु किञ्चित् भिन्नप्रकारेण वदामः। किं वदामः? एकं वाक्यं वदामः। बालकः इति स्टाण्डर्ड् स्वीकुर्मः। बालकः वा रामः वा यः कोऽपि भवतु, चिन्ता नास्ति। बालकः गच्छति, बालकः गच्छन् अस्ति, पुल्लिङ्गे एव तत्र, अस्तु वा ज्योति भगिनी? स्मरति अनन्तरं वाक्यद्वयम्। आगच्छति, बालिका आगच्छति, भगिनी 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 बालकः पुल्लिङ्गे पुल्लिङ्गे पुल्लिङ्गे, महिलाः अनन्तरम् आगच्छन्ति। प्रथमं पुरुषाः आगत्य स्वच्छीकरणं कुर्वन्ति प्रथमम्, अनन्तरमेव महिलाः आगच्छन्ति। वदतु। बालकः आगच्छति, बालकः आगच्छन् अस्ति। आगच्छन् अस्ति। हितेश महोदय। इच्छति, इच्छत्, इच्छन्, बालकः इच्छन् क्रीडति। न न न महोदय, बालकः इच्छन् अस्ति, चिन्ता नास्ति। बालकः इच्छति, बालकः इच्छन् अस्ति, पर्याप्तम् अस्ति, चिन्ता नास्ति। दिनेश महोदय। उत्तिष्ठति, बालकः उत्तिष्ठति, बालकः उत्तिष्ठन् अस्ति। सम्यक्। विमला भगिनी। बालकः धावन् अस्ति। बालकः प्रथमं बालकः धावति। बालकः धावन् अस्ति। भगिनी वाक्यद्वयं। बालकः धावति इति एकं वाक्यं। धावत्, बालकः धावन् अस्ति। धावति उक्तवती न, वदतु। न, भवती धावति इति उक्तवती। धावति, बालकः धावन् अस्ति। अस्तु, तथा तत्र किमर्थम् इत्युक्ते अहं पूर्वमपि उक्तवान्, यत् वयं जानीमः तद् स्वीकुर्मः, ततः नूतनं। सो बालकः धावति जानीमः, बालकः धावन् अस्ति नूतनं, तत् कुर्मः, तेन वयम् अवगच्छामः। बालकः पिबति, बालकः पिबन् अस्ति। सबिहा भगिनी। बालकः त्यजति, बालकः त्यजन् अस्ति। सम्यक्। विद्या भगिनी। बालकः वदति, बालकः वदन् अस्ति। अस्तु। चन्दा भगिनी। बालकः पृच्छति, बालकः पृच्छन् अस्ति। कृष्णा महोदय। बालकः इच्छति, बालकः इच्छन् अस्ति। अस्तु।
क्रमेण कुर्वन्तः स्मः वा अथवा एवमेव अत्र तत्र वा? तत्र स्मरति इति आसीत्, ततः क्रमेण अस्तु, चिन्ता नास्ति। क्रमशः कुर्मश्चेत् तेन किं भवति, सर्वेषां क्रियापदानां रूपाणि जानीमः वयं। सः उद्देशः तत्र। एकः महोदय, प्रश्नः अस्ति महोदय। हा, बालकः अस्ति, बालकः सन् अस्ति भविष्यति वा? तत्र तु तद् न भवति। तत्र समानं क्रियापदं समानधातुः समानधातवे न भवति। अस्तु। गच्छन् गच्छति न, गच्छन् अस्ति। तदर्थमेव तद् अस्ति, वयं तदर्थमेव तस्मिन् समये वयं वाक्यं न कृतवन्तः, केवलं किं कृतवन्तः, रूपाणि उक्तवन्तः। अस्ति, सत्, सन् इति रूपम्। शिवमहोदय प्राप्तवान् हैण्डौट्? आं प्राप्तवान्। प्राप्तवान्। बालकः नयति, बालकः नयन् अस्ति। अस्तु, चक्रमहोदय। बालकः पश्यति, बालकः पश्यन् अस्ति। सार्णिकर महोदय। बालकः उपविशति, बालकः विशन् अस्ति। उपविशन् अस्ति। हाँ, देवशीष। ददाति, बालकः ददाति, बालकः ददन् अस्ति। हाँ, ददत्, हाँ, ददत् अस्ति तत्र। हाँ, तत्र तु कश्चित् भेदः, तत्र अपवादः। सो ददत् इत्येव भवति, ददन् न भवति, ददत् इति भवति। ददाति, ददत् इत्येव। सो तत्र तकारान्तः पुल्लिङ्गः ददत् शब्दः प्रथमा विभक्ति एकवचनान्तरूपं ददत् इत्येव भवति। अस्तु वा? कश्चित् अपवादः तत्र। हाँ, शरश्री भगिनी। बालकः क्रीणाति, बालकः क्रीणान् अस्ति। क्रीणन् अस्ति, क्रीणान् क्रीणन् अस्ति, क्रीणन् अस्ति, बालकः क्रीणन् अस्ति। क्रीणत्, क्रीणन्, क्रीणन् और क्रीणत्, क्रीणन् क्रीणन् क्रीडन्, क्रीणन् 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 और क्रीणत्। क्रीणत् इति रूपं, क्रीणन् इति क्षम्यतां, क्रीणत् इति शब्दः, क्रीणन् इति रूपम्। अवगतम्। अस्तु, तर्हि अत्र एकरीत्या एतत् सुलभं पुल्लिङ्गे। तत्र किम् अस्ति, वयं सामान्यतया तत्र क्रियापदम् अस्ति लट्लकारे, पठति अस्ति। पठति इति एकवचने, बहुवचने किं भवति, पठन्ति, पठन्ति इति भवति। पठन्ति, तत्र ति अस्ति किल, गृहं प्रेषयन्तु, विरामं स्वीकरोतु, अवशिष्टं किं, पठन्, पठन्, तदेव रूपम्। अस्तु वा? सुलभं। केवलं लट्लकारे बहुवचने यद् रूपं भवति किल, तद् रूपं स्वीकुर्मः। ति इति अस्ति किल, तद् निष्कासयामः। यद् अवशिष्यते तदेव प्रथमा विभक्ति एकवचनान्तरूपं पुल्लिङ्गे, शत्रुप्रत्ययान्तरूपम्। अस्तु वा? आं महोदय। सो एकरीत्या सुलभं भवति। मीन् सत्यं, सर्वदा कुत्रचित् अत्र तत्र अपवादः भवति। सामान्यनियमः एषः। अस्तु वा? 90% इति चिन्तयन्तु, 90 to 95% एषः नियमः। ददति, ददत् अस्य प्रकारे अहम् अपवादः तत्र अपवादः। तत्रापि एकरीत्या ददति इति अस्ति, इ गच्छति, ददति इति भवति तत्र। अहम् उक्तवान् किल, यत्र कुत्रापि नियमः इति भवतु, नियमः इत्युक्ते अपवादः अपि भवति सर्वदा किल। तथा अस्तु, सामान्यतया तथा अस्ति। अवगतं? सो भवन्तः किं कुर्वन्तु, यत्किमपि क्रियापदं, क्रियापदस्य लट्लकारे प्रथमपुरुषे बहुवचनरूपं किं भवन्तः जानन्ति चेत्
तत्र ति इति भवति किल तद् निष्कासयन्ति यद् अवशिष्यते तदेव रूपं पुल्लिङ्गे शत्रन्ते पुल्लिङ्गे प्रथमा विभक्तौ एकवचनान्तरूपं भवति तावदेव सुलभम् अस्तु वा अनन्तरम् अन्यरूपाणि कथं बहु सुलभं वयं जानीमः तकारान्तः पुल्लिङ्गः मम पुत्रः मरुत् शब्दः मरुतौ मरुतः भवान् कदाचित् किञ्चित् भेदः भवति भवान् भवन्तौ भवन्तः महान् महन्तौ महन्तः तथा महन्तं भवन्तं मरुतं गच्छन्तम् इति तथा भवति गच्छन्तं पठन्तं लिखन्तं परन्तु अत्र किमस्ति विशेषणत्वेन भवति विशेषणं नाम उदाहरणं बालकः गच्छन् अस्ति एकरीत्या विशेषणम् इत्युक्ते किं तत्र किञ्चित् रीअरेञ्ज् करणीयं भवति गच्छन् बालकः अस्ति इति वाक्यं तत्र बालकः गच्छन् अस्ति परन्तु गच्छन् इति विशेषणं भवति विशेषणं नाम विशेषस्य पूर्वं लिखामः अथवा वदामः तेन किं भवति गच्छन् बालकः अस्ति पठन् बालकः अस्ति पश्यन् बालकः अस्ति पिबन् बालकः अस्ति लिखन् बालकः अस्ति इति भवति अवगतम् इदानीं बालकः अस्ति अन्य कोऽपि जनः रामः बालकं पश्यति बालकः गच्छति रामः बालकं पश्यति इदानीं वयं शत्रन्तरूपं तत्र योजयामः कथं योजयामः बालकः गच्छति किं भवति शत्रन्तरूपं तत्र योजयामश्चेत् बालकः गच्छन् अस्ति तदेव वयं गच्छन् इति तत्र आरम्भे वदामः गच्छन् बालकः अस्ति गच्छन् बालकः अस्ति अन्यः कश्चित् रामः इति अपरः जनः थर्ड पार्टी सः इदानीं सः बालकः अस्ति किल तं बालकं पश्यति रामः बालकं पश्यति इदानीं किं जातं गच्छन् बालकः अस्ति इदानीं बालकः एव नास्ति उत्तमः बालकः तथा गच्छन् बालकः तत्र एवं पदद्वयमस्ति तत्र किं वदामः रामः तदपि तृतीया विभक्ति भवति विशेषण विशेष्य भावः भवन्तः पठितवन्तः गतवर्गे विशेषस्य यद् लिङ्गं तदेव लिङ्गं विशेषणस्य या विभक्तिः सा एव विभक्तिः विशेषणस्य यद्वचनं तदेव वचनं विशेषणस्य इत्युक्ते गच्छन् बालकः बालकः इति प्रथमा विभक्तिः तदर्थम् अत्र प्रथमा विभक्तिः बालकः इति पुल्लिङ्गं तदर्थं गच्छन् इति पुल्लिङ्गं परन्तु इदानीं बालकम् इति अस्ति रामः बालकं पश्यति इति अस्ति सो गच्छन् इति अस्ति तस्य रूपं किं भवति गच्छन्तं बालकं पश्यति अवगतम् अवगतवन्तः वा तदर्थमेव गतवर्गे यदा वयं भाषाप्रवेश प्रथमभागं पठितवन्तः आरम्भे विशेषण विशेष्य भावे बहु पठितवन्तः तत्पूर्वमपि पठितवन्तः वयम् अभ्यासदर्शिनी समये अपि विशेषण विशेष्य भावः इति यः पाठ्यांशः वर्तते सः पाठ्यांशः किं वदामः तत्र अतिमुख्यः पाठ्यांशः तत्रैव यदा वयं वदामः लिखामः दोषान् कुर्मः अधुनापि अनेके जनाः उदाहरणं गत सप्ताहान्ते अहम् उक्तवान् किल गतसप्ताहान्ते वा स्मृतवान् इदानीं तत्पूर्वतनसप्ताहान्ते शिकागो नगरे अस्माकं मेलनम् आसीत् गोष्ठी अनेके कार्यकर्तारः आगतवन्तः कदाचित् अनेके तत्र अस्मिन् वर्षस्य अथवा
अस्य वर्षे इति उक्तवन्तः। दोषः तत्र किमर्थम्? अस्मिन् वर्षे, वर्षे इति सप्तमी विभक्तिः, अस्मिन् इति वक्तव्यम्, अस्मिन् वर्षे इति। अथवा वर्षस्य भवति चेत् षष्ठी, अस्य वर्षस्य इति। परन्तु कदाचित् वयं अहमपि दोषं करोमि, तत्र केचन तथा दोषं कृतवन्तः इति तत्र तथा न वदामि। मम कथनस्य आशयः कः इत्युक्ते विशेषण विशेष्य भाव विषये अवधानं वयं सम्यक् दद्मश्चेत् तादृश सामान्य दोषः न भवन्ति संभाषण समये लेखन समये अपि। अस्तु वा? सो सर्वदा विशेषणमस्ति चेत् विशेष्यं यथा भवति लिङ्गं विभक्तिः वचनं तदनुगुणमेव विशेषणस्यापि। अस्तु वा? सो गच्छन्तं बालकं, रामः गच्छन्तं बालकं पश्यति। रामः गच्छति, रामः स्वयं अथवा रामः पठति। अस्तु वा? न वदति इति वदामः। लेट्स् मेक् लिटिल बिट तत्र व्यवहारशुद्धता अपि भवति वाक्ये। व्याकरणशुद्धता व्यवहारशुद्धता इति शुद्धता द्वयं वयं तत्र। व्याकरणशुद्धता इत्युक्ते व्याकरणं सम्यक् अस्ति, व्यवहारशुद्धता कदाचित् तथा न भवति, व्यवहारे तथा न भवति। तर्हि इट् मेक्स् किं वदामः, एन् अकाडेमिक् एक्सर्सैस् वाक्यं भवति, उपयोगः नास्ति तेन। तदर्थमेव यदा वदामः उदाहरणानि व्याकरणसमपि शुद्धं भवतु, व्यवहार अनुसारमपि शुद्धं भवतु। अस्तु, रामः वदति, बालकः गच्छन् अस्ति, इदानीं वदति, रामेण सह बालकः अपि अस्ति। कथं वदामः? रामः गच्छन्तं बालकं वदति। गच्छन्तं बालकं। सो हितेश महोदयः सम्यक् अस्तु वदति मास्तु, तत्र गायति, वदति नास्ति, गायति। गच्छता बालकेन सह गच्छता बालकेन, तत्र तृतीया विभक्तिः। बालकेन सह गायति, बालकः अपि गायति, रामः अपि गायति। रामः बालकेन सह गायति, सः तु गच्छति बालकः, रामः गच्छता बालकेन सह गायति। रामः तत्र दीपावली पर्व कालः मधुरं ददाति। गच्छते बालकाय गच्छते इति चतुर्थी तत्र। रामः गच्छते बालकाय, बालकाय ददाति, चतुर्थी बालकाय, बालकं ददाति न, तत्र दोषः भवति, विद्या नास्ति। चतुर्थी बालकाय ददाति, बालकाय किं ददाति? मधुरं ददाति। कीदृशे बालकाय? गच्छते बालकाय, क्षम्यतां, कीदृशेन, कीदृशाय बालकाय, क्षम्यतां, कीदृशाय बालकाय? गच्छते बालकाय। अस्तु वा? इदानीं रामः स्वीकरोति, धनं स्वीकरोति। रामः गच्छतः बालकात् स्वीकरोति। गच्छतः बालकात् धनं स्वीकरोति, धनं स्वीकरोति अथवा फलं स्वीकरोति। धनं मास्तु, फलं। किमर्थं धनं? सर्वदा फलं स्वीकरोति अथवा मधुरं स्वीकरोति। अस्तु, इदानीं तत्र किं वदामः, बालकः अस्ति, बालकस्य गृहं गच्छति रामः। रामः गच्छतः बालकस्य गृहं गच्छति। सत्यं। इदानीं किं जातं? व्यवहारशुद्धता किञ्चित् अधोगति। मीन् केवलम् इदम् अकाडेमिक् एक्सर्सैस् अभवत्। तदेव तत्र किं करणीयम् इत्युक्ते
एकमेव तत्र क्रियापदम् अथवा तस्य रूपं स्वीकृत्य कुर्मश्चेत् एवं भवति, चिन्ता नास्ति। इदानीं तत्र एषः रामः, तस्य स्नेहः अस्ति, स्नेहः। रामः गच्छति बालके गच्छति बालके रामस्य स्नेहः अस्ति, रामस्य स्नेहः, तत्र रामः स्निह्यति, स्निह्यति तत्र क्रियापदं तत् सम्यक् भवति। रामः गच्छति बालके स्निह्यति, तस्य स्नेहः वर्तते इति अर्थः। सो एवं तत्र रूपाणि भवन्ति, शत्रुरूपाणि। अस्तु वा? एवमेव एकवचने उक्तवन्तः, तदेव द्विवचने भवितुम् अर्हति, बहुवचने भवितुम् अर्हति, परन्तु यथा योग्यं तत्र कुर्मः। अस्तु वा? इदानीम् एतत्तु पुल्लिङ्गे अभवत्, तर्हि स्त्रीलिङ्गे कथं भवति? इदानीं ज्योति भगिनी न जानामि, काचित् किमर्थं स्त्रीलिङ्गरूपाणि न वदामः? इदानीं वदामः। रामः गच्छति बालिका होल्ड् तत्र मा गच्छन्तु, अहं वदामि, अनन्तरं वदन्तु, यदा पृच्छामि तदा वदन्तु। इदानीं किम् अस्ति? यदा स्त्रीलिङ्गरूपं तत्र भवति, तत्र किञ्चित् किञ्चित् तावत् सुलभं नास्ति। पुल्लिङ्गशत्रन्तरूपाणि सुलभतया वयम् अवगन्तुं शक्नुमः। यथा उक्तवान्, पठति पठन्ति, ति निष्कासयामः, पठन् रूपं भवति, ततः पठन् पठन्तं पठता पठते पठतः पठतः पठति इति रूपाणि एकवचने भवन्ति, सुलभम्। परन्तु स्त्रीलिङ्गे कथं भवति? स्त्रीलिङ्गे किं करणीयम् इत्युक्ते तदेव स्वीकरणीयं, गच्छति गच्छन्ति, परन्तु गच्छन्ति अस्ति किल, तत्र ह्रस्व इकारः अस्ति। ह्रस्व इकारः अस्ति, तत्र किं करणीयम् इत्युक्ते सः ह्रस्व इकारः तद् दीर्घः इकारः भवतु, ईकारः भवतु, गच्छन्ति गच्छन्ति इति भवति। अस्तु वा? बालिका गच्छति, बालिका गच्छन्ती अस्ति। अस्तु वा? एषः नियमः कुत्र भवति? एषः नियमः यत्र यत्र तत्र गच्छति इति अस्ति, ति इति अस्ति। ति पूर्वं किम् अक्षरमस्ति? अकारः। किम् अक्षरमस्ति? अकारः। अकारः अस्ति वा अन्यथा अस्ति वा? इकारः। पठति इति अस्ति, पठति इत्यत्र ति इति अस्ति, तत्पूर्वं किम् अस्ति? अकारः। यथा चक्रमहोदय उक्तवान्, हितेश महोदय केन उचित उक्तम् इदानीम्, अ इति अस्ति। ति पूर्वम् अकारः अस्ति चेत्, यथा अहम् इदानीम् उक्तवान् किल, नियमः, बहुवचन रूपं स्वीकुर्मः, तत्र इ इति भवति, तद् दीर्घं कुर्मः इति, इत्युक्ते गच्छन्ति पठन्ति पश्यन्ति तथा भवति। अस्तु वा? पिबन्ति तथा भवति। अवगतम्? आम् अथवा न? परन्तु अकारः नास्ति, इत्युक्ते ह्रस्वः अकारः नास्ति, अन्यत् किमपि स्वराक्षरम् अस्ति इति चिन्तयामः। किं वदा? तत्र भेदः भवति। अ इतर स्वरः अस्ति इति चिन्तय। आ इत्युक्ते आ नास्ति, आ अस्ति, इ अस्ति, ई अस्ति, उ अस्ति, ऊ अस्ति, ऋ अस्ति, लू अस्ति, ओ अस्ति, ए अस्ति, ऐ अस्ति, ओ अस्ति, औ अस्ति, अन्य किमपि स्वराक्षरमिति चिन्तयामः। अ अथवा
अ इतर स्वरः इति चिन्तयामः। तत्र किञ्चित् भेदः भवति। तत्र किमस्ति, तत्र इदानीं गच्छन्ति इति अस्ति, ती इति अस्ति, तत्पूर्वं किम् अस्ति? नकारः नकारः। न न न नकारः, ता था दा धा न नकारः। आम् यदि तत्र स्वरः आ नास्ति, अन्यः स्वरः भवति, तत्र नकारः न भवति। उदाहरणं करोति इति अस्ति, तत्र कुर्वन्ति इति न कुर्वती इति भवति। अवगतम्? कुर्वती इति भवति। अस्तु वा? तथैव तत्र उदाहरणं ददाति इति भवति, ददति इति भवति, ददति इति भवति। अस्तु वा? तत्र तथैव करोति, शृणोति, शृण्वति इति भवति, शृण्वति, शृण्वन्, शृण्वति, शृण्वन्ति न। अस्तु वा? इदानीं किं कुर्मः? शीघ्रं तत्र वयं क्रियापदकोष्ठकं पुनः गच्छामः क्रमशः। इदानीं I want you to do one by one. Don't jump. Don't do out of the thing. क्रमशः गच्छामः। पठति ततः आरभ्य। अस्तु वा? ज्योति भगिनी आरम्भं करोतु। तो इदानीं किं कुर्मः? वयं वाक्यचतुष्टयं वदामः। बालकः पठति, बालकः पठन् अस्ति, बालिका पठति, बालिका पठन्ती अस्ति। अवगतम्? वाक्यचतुष्टयं। शीघ्रं शीघ्रं ज्योति भगिनी। क्रीडति, बालकः क्रीडति, बालकः क्रीडन् अस्ति, बालिका क्रीडति, बालिका क्रीडन्ती अस्ति। अस्तु, हितेश महोदय। भवति, बालकः भवति मास्तु, तत्र तु भवति अस्ति, सामान्य भवति अस्ति, तद् स्किप् कुर्मः अनन्तरं। बालकः लिखति, बालकः लिखन् अस्ति, बालिका लिखति, बालिका लिखन्ती अस्ति। दिनेश महोदय। बालकः खादति, बालकः खादन् अस्ति, बालिका खादति, बालिका खादन्ती अस्ति। खादन्ती अस्ति, पार्वती। विमला भगिनी। बालकः हसति, बालकः हसन् अस्ति, बालिका हसति, बालिका हसन्ती अस्ति। सबिहा भगिनी। बालकः मिलति, बालकः मिलन् अस्ति, बालिका मिलति, बालिका मिलन्ती अस्ति। चंदा भगिनी। बालकः हसति, बालकः हसन् अस्ति, बालिका हसति, बालिका हसन्ती अस्ति। अस्तु, क्रमः किञ्चित् गतः, चिन्ता नास्ति। विद्या भगिनी। बालकः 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 निन्दति, बालकः निन्दन् अस्ति, बालिका निन्दति, बालिका निन्दन्ती अस्ति, निन्दन्ती अस्ति। कृष्ण महोदय। बालकः धावति, बालकः धावन् अस्ति, बालिका धावति, बालिका धावन्ती अस्ति। अस्तु, इदानीं किं कुर्मः? शीघ्रं तत्र पेज् 5 पेज् 6 द्वयमपि पश्यामः। कालम् 1 यत्र यत्र ति पूर्वं ह्रस्वः अकारः नास्ति, तत्र रूपं किं भवति तद् वदामः। इत्युक्ते उदाहरणं
ददाति तथा केवलं शीघ्रं कोऽपि वक्तुं शक्नोति ददाति ददन् न ददाति ददत् भवति तत्र अपवादः बालकः ददत् अस्ति ददत् ददत् ददति ददति अस्ति ददन्ति न ददन्ति क्षम्यतां महोदय बालकः ददत् अस्ति बालिका ददति अस्ति नकारः न भवति ह्रस्व अकारः नास्ति तर्हि नकारः नास्ति अनन्तरं रोदिति अस्ति किल रोदिति रुदन् बालिकः रुदन् अस्ति बालिका रुदति अस्ति अनन्तरं ददाति रोदिति शृणोति बालकः शृण्वन् अस्ति बालिका शृण्वती अस्ति करोति बालकः कुर्वन् अस्ति बालिका कुर्वती अस्ति एतद् विहाय अन्यत् किमपि अस्ति वा ददाति रोदिति शृणोति करोति गृह्णाति गृह्णन् अस्ति गृह्णति अस्ति गृह्णति अस्ति अस्तु वा महोदय जानाति जानाति अपि जानन् अस्ति जानति अस्ति तथैव शक्नोति शक्नुवन् अस्ति शक्नुवती अस्ति शक्नुवन् शक्नुवती क्रीणाति क्रीणन् क्रीणति निद्राति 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 तत्र निद्राति निद्रन् निद्रन् और निद्रत् निद्रति स्त्रीलिङ्गे प्रायः निद्रत् इति प्रायः निद्रात् न निद्रत् एव स्यात् अहमपि न स्मरामि इदानीं वदामि अनन्तरम् अस्तु वा सो एवं तत्र स्त्रीलिङ्गे तथा रूपाणि भवन्ति परन्तु तस्य रूपाणि कथं सुलभं किमर्थं वयं तु जानकी शब्दरूपाणि जानीमः ईकारान्तः स्त्रीलिङ्गः जानकी शब्दः वदन्तु जानकी जानक्यौ जानक्यः जानकी जानक्यौ जानकीः जानक्या जानकीभ्यां जानकीभिः तथैव एतत् सर्वं रूपाणि एतेषां सर्वेषां शत्रन्त तत्र स्त्रीलिङ्गे रूपाणि शत्रन्तानां रूपाणि भवन्ति यथा पठति पठन्ति पठन्त्यौ पठन्त्यः पठन्तीं पठन्त्यौ पठन्तीः पठन्त्या पठन्तीभ्यां पठन्तीभिः पठन्त्यै पठन्तीभ्यां पठन्तीभ्यः पठन्त्याः पठन्तीभ्यां पठन्तीभ्यः पठन्त्याः पठन्त्योः पठन्तीनां पठन्त्यां पठन्त्योः पठन्तीषु इति रूपाणि सुलभ यथा जानकी शब्द यथा जानकी शब्दस्य रूपाणि जानीमः तथैव एतेषां रूपाणि अस्तु वा पुल्लिङ्गे अभवत् स्त्रीलिङ्गे अभवत् नपुंसकलिङ्गे इदानीं न आवश्यकं परन्तु तथापि किञ्चित् वदामि अत्र तु तत् रूपं तु वयं जानीमः नपुंसकलिङ्गे किं भवति केवलं प्रथमा विभक्ति द्वितीया विभक्ति एव तत्र रूपाणि भिन्नानि तृतीया विभक्तितः आरभ्य तत्र किं भवति यथा पुल्लिङ्गे रूपाणि भवन्ति तथा रूपाणि भवन्ति समानानि रूपाणि भवन्ति तावदेव तो तत्र तु पठत् इति एव भवति गच्छत् वाहनं गच्छत् अस्ति तकारान्तः नपुंसकलिङ्गः गच्छत् शब्दः तत्र शब्दः तु समानः पुल्लिङ्गे नपुंसकलिङ्गे तकारान्तः एव भवति
रूपं तत्र गच्छन् गच्छन्तौ गच्छन्तः, अत्र तु गच्छत् गच्छति गच्छन्ति इति भवति। गच्छन्ति तत्र लट्लकारे रूपमस्ति किल, तथैव अत्रापि भवति। परन्तु अत्र तु शब्दरूपं, तत्र तु क्रियापदस्य रूपं लट्लकारे। गच्छत् गच्छति गच्छन्ति इति भवति। गच्छत् गच्छति गच्छन्ति प्रथमविभक्तौ। द्वितीयविभक्तौ समानरूपं गच्छत् गच्छति समानरूपाणि। गच्छत् गच्छति गच्छतेव गच्छन्ति गच्छतेव तदेव समानानि प्रथमा द्वितीया। अनन्तरं तृतीयविभक्तितः आरभ्य यथा पुल्लिङ्गे भवति तथा गच्छता गच्छद्भ्यां गच्छद्भिः तथा भवति। अस्तु वा? तर्हि तद् ज्ञातवन्तः इदानीं, तद् नावश्यकं। किञ्चित् केवलम् अभ्यासार्थं भवन्तः कुर्वन्तु वाहनविषये। अस्तु, एतदेव शत्रुप्रत्ययः, अन्यत् किमपि न। अभ्यासः करणीयः, कुर्वन्तः कुर्वन्तु। शानच् इति भवति। यथा शत्रुविषये शानच् विषये अपि तत्र पैकिङ्ग् मेटीरियल् अस्ति। तत्र किं भवति? शकारः पैकिङ्ग् मेटीरियल्, अनन्तरं अन्ते चकारः अस्ति, चकारः पैकिङ्ग् मेटीरियल्। अवशिष्टं किं? नकारः नकारः हन् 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 शानच् इति अस्ति। आन् आन् आना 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 शकारः गच्छति, केवलं शकारः। आ इति शानच् शा इति भवति, आ भवति, नकारः भवति, अकारः भवति, केवलं चकारः गच्छति। तदेव चकारः गच्छति, चकारः गच्छति, शा च गच्छतः आन इति भवति। तेन किं भवति? एकरीत्या बहु सुलभम्। अत्र तु आन, अत्र किं भवति? वर्तते, आत्मनेपदीरूपं किल, वर्तमान, वर्तमानकालः। शानच् प्रत्ययः तत्र वर्तमान, वर्तमानकालः, वर्तते वर्तमान, तत्र म इति भवति। किमर्थं तदनन्तरं पठामः। वर्तते वर्तमान इति नकारः नकारान्तः, क्षम्यतां अकारान्तः अकारान्तः पुल्लिङ्गः वर्तमानशब्दः। यथा रामः रामः रामो रामाः, वर्तमानः वर्तमानौ वर्तमानाः इति। नपुंसकलिङ्गे अपि तदेव। अकारान्तः नपुंसकलिङ्गः वर्तमानशब्दः, वर्तमानं वर्तमाने वर्तमानानि इति भवति। बहु सुलभं तत्र। सो तत्तु वर्धते वर्धमान, शोभते शोभमान शोभमान, राजते राजमान राजमान तथा तत्र तावदेव। याचते याचमान तथा भवति। भवन्तः प्रायः एतत् श्रुतवन्तः पूर्वम्। एतदेव प्रवर्तमानः। प्रवर्तमानः इत्युक्ते कश्चित् प्रोग्राम्, कार्यक्रमः प्रवर्तते। प्रवर्तमाने कार्यक्रमे कश्चित् राजकीयपुरुषः एवम् उक्तवान् इति। वर्तमाने अवगतं। सो पुल्लिङ्गे नपुंसकलिङ्गे वर्तमान इति, स्त्रीलिङ्गे वर्तमाना, सीता इव। आकारान्तः स्त्रीलिङ्गः वर्तमाना शब्दः, सीता सीते सीताः, वर्तमाना वर्तमाने वर्तमानाः इति भवति। इदानीं वर्तमान तद् स्वीकुर्मः। किं कुर्मः इत्युक्ते तत्र योजयामः। कथं योजयामः? उदाहरणं कार्यक्रमः, अनन्तरं प्रवचनं, कार्यक्रमः प्रवचनं, किं किं कुर्मः? शाला, शाला इति स्वीकुर्मः। अस्तु वा? कार्यक्रमः शाला, नृत्यशाला, शाला नृत्यशाला, कार्यक्रमः नृत्यशाला, प्रवचनं।
एतत् स्वीकृत्य भाषणं प्रवचनं मास्तु भाषणम् इति चिन्तयामः। प्रवर्तते इति क्रियापदम् अहं वदामि, भवन्तः शानच् प्रत्यय रूपं तत्र वदन्तु, अस्तु वा? कार्यक्रमः प्रवर्तते। वर्तमानः कार्यक्रमः प्रवर्तमानः प्रवर्तते अहं उक्तवान् प्रवर्तमानः कार्यक्रमः इति विशेषणं विशेषं प्रवर्तमानः अथवा कार्यक्रमः प्रवर्तमानः अस्ति इति तत्र, अस्तु वा? हा, नृत्यशाला प्रवर्तते। प्रवर्तमाना शाला शाला अस्ति। हाँ, भाषणं प्रवर्तते। अस्ति, प्रवर्तमानं भाषणम् अस्ति, अस्तु वा? हाँ, सो तदेव तत्र भिन्नानि रूपाणि योजयितुं शक्नुमः। यथा रामः रामं, रामेण रामाय, रामात् रामस्य, रामे, तथा प्रवर्तमानः प्रवर्तमानं प्रवर्तमानेन प्रवर्तमानाय प्रवर्तमानात् प्रवर्तमानस्य तथैव स्त्रीलिङ्गे प्रवर्तमाना सीता, सीते, सीता, सीता, सीतया, तथा प्रवर्तमानायै, प्रवर्तमानायै, सीतायै, प्रवर्तमानायै प्रवर्तमानायाः अस्तु, तावदेव सुलभम् अवगतम्? हा, मीन् सुलभं नाम पुनः यथा पूर्वम् उक्तवान् शत्रुप्रत्ययविषये 90% एवं भवन्ति, 15% उदाहरणं शेते शयानः इति भवति, तत्र शेते शयानः, तथा निद्राणः, तत्र किञ्चित् तावत् सुलभं न भवति अपवादरूपेण, तद् अनन्तरं वयं पठामः। अपवाद अनन्तरं प्रथमं किमर्थम् अपवादमेव पठामश्चेत् मूलं यदस्ति तदेव न स्मरामः, अपवादम् अनन्तरं पठामः। प्रथमं तु सामान्यतया यथा भवति नियमानुसारं तद् पठामः, अस्तु वा? एतदेव शत्रु शानच् अवगतवन्तः वा? आम् आम् हा, तत्र भवतां कृते न आवश्यकं, तथापि वदामि। अस्तु, व्याकरणे तत्र एतदस्ति, शत्रुप्रत्ययः वा शानच् प्रत्ययः वा, तस्य प्रयोगः प्रथमा विभक्तौ न आवश्यकः इति। तत्र इत्युक्ते प्रथमा विभक्तिं विहाय अन्यासु विभक्तिषु तस्य प्रयोगः भवितुमर्हति इति एकः अभिप्रायः। अन्य अभिप्रायः वर्तते, न चिन्ता नास्ति, प्रथमा विभक्तौ अपि भवितुम् अर्हति इति। किमर्थम् इत्युक्ते कालिदासः, वाल्मीकिः इत्यादयः अपि प्रयोगं कृतवन्तः सन्ति, दर्शितवन्तः सन्ति, भवितुम् अर्हति इति द्वितीय अभिप्रायः। सो वयं तु वि आर् नाट् देर्, वयं तु छात्राः, चिन्ता नास्ति, वयं तु प्रथमाविभक्तौ अपि कुर्मः। परन्तु एतद् अवगच्छन्तु, बालकः अस्माकं कृते बालकः गच्छति अथवा बालकः गच्छन् अस्ति इति यद् वाक्यम् अस्ति, दट्स् ईक्वल् टु बालकः गच्छति। अवगतं? बालकः गच्छन् अस्ति is the same thing as बालकः गच्छति, अस्तु वा? तत्र बहु तत्र किं वदामः, स्प्लिटिंग द हेयर, तादृशं किमपि न आवश्यकम् अस्माकं कृते। यत्र यत्र वयं बालकः गच्छन् अस्ति लेखितुम् इच्छामः, तत्र तत्र बालकः गच्छति लिखामः, उत्तमं, सम्यक्, चिन्ता न करणीया, अस्तु वा? अवगतं? परन्तु अन्यासु विभक्तिषु
द्वितीया तृतीया चतुर्थी इत्यादिषु विभक्तिषु इत्युक्ते तत्र तत्र तु गच्छन्तं बालकं गच्छता बालकेन एवं तत्र तु योजयामः। केवलं प्रथमा विभक्तौ बालकः गच्छति बालकः गच्छन् अस्ति द्वयमपि शुद्धं। यत्र बालकः गच्छन् इति लेखितुम् इच्छामः तत्र बालकः गच्छति लिखामः, चिन्ता नास्ति। अस्तु, and it will apply to Shanach also. तत्र कार्यक्रमः प्रवर्तमानः अस्ति इक्वल टू कार्यक्रमः प्रवर्तते, चिन्ता नास्ति। आम् do you know the again beauty of Sanskritam here? So etena kim bhavati, do you know the beauty of krut pratyayah? What are they doing? Tatra kachit kriya asti, and they are taking that kriya and making it as a part of the visheshanam tatra. Tena kim bhavati, you can add one more kriya tatra. Udaharanam, hasan balakah patati. Kalachit kashchit balakah gacchati, hasan gacchati, patati. He's not paying attention. So tatra kriya dvayamapi tatra uyojitum shaknumaha. Tatra. So evam तादृश एतद् भवितुम्, I mean अन्यासु भाषासु अपि अस्ति, नास्ति इति न, परन्तु अत्र तु it is made into a किं वदामः systematic way. तत्र कृत् प्रत्ययानां सः एव विशेषः। द्वितीयां क्रियां तत्र सुलभतया योजितुं शक्नुमः एतेन। अस्तु वा? यदि वयं पश्यामः रामायणं भगवद्गीताम् अन्य एतद् कृदन्तरूपाणि अनेकानि तत्र बहूनि भवन्ति तत्र। अस्तु, कोऽपि प्रश्नः? अहं सम्यक् न स्मरामि, परन्तु भगवद्गीतायाम् एकः श्लोकः अस्ति, पश्यन् जिघ्रन् स्पृशन्। सत्यं सत्यम्। अनन्तरम् अस्माकं तृतीयश्लोकः संस्कृतस्य कृते जीवन् जीवति जीवन् यजति यजन् तत्रापि अस्ति शत्रुप्रत्ययः। सत्यं, तत्र पञ्चमः अध्याये आगच्छति इति चिन्तयामि प्रायः। सो इत्युक्ते यत्किमपि सः कृष्णः वदति अर्जुनं, कश्चित् जनः अहं किमपि न कर्म करोमि इति तिष्ठति, तथापि सः कर्म करोति एव। किमर्थं ते सः जिघ्रति, सः श्वसिति, अनन्तरं तस्य शरीरे इतोपि अन्याः क्रियाः प्रवर्तमानाः भवन्ति, सो तर्हि सः तु सः स्वयं चिन्तयेत् अहं निष्कर्मः इति, परन्तु सः कर्म करोति इति तत्र वदति। सम्यक्। तर्हि अन्य प्रश्नः अस्ति वा? तर्हि अत्र एकवारं पश्यामः अत्र किमपि अवशिष्टं वा इति, तदनुगुणं तत्र विशेषणत्वेन शत्रुशानचो तदभवत्। तथैव क्तवत् प्रत्ययः अपि तस्यापि तत्र उदाहरणं बालकः गतवान् अस्ति, तदेव किं कुर्मः, गतवान् बालकः अस्ति। सो तत्रापि तदेव गतवान्, तत्र तु यथा भवान्, भवन्तं, भवता, भवते, भवतः, भवतः, भवति, तथैव गतवान्, गतवन्तं, गतवता, गतवते, गतवतः, गतवतः, गतवति इति भवति। तावदेव। सो उदाहरणं गतवान् बालकः, गतवन्तं बालकं, रामः गतवन्तं बालकं पश्यति, रामः गतवता बालकेन सह गायति, रामः गतवते बालकाय मधुरं ददाति, रामः
गतवतः बालकात् फलं स्वीकरोति अथवा मधुरं स्वीकरोति। रामः गतवतः बालकस्य गृहं गच्छति। रामः गतवती बालके स्निह्यति। समान तद् क्रिया तत्र रामः इत्यादि उदाहरणानि तानि एव पदानि। अवगतं? तथैव गतवती तत्र तु इतोपि सुलभं जानकीवत्। ईकारान्तः स्त्रीलिङ्गः जानकी शब्दः। गतवती गतवतीं गतवत्या गतवत्यै गतवत्याः गतवत्याः गतवत्याम् इति रूपाणि। अस्तु तावदेव। कोऽपि प्रश्नः अत्र? तो तर्हि वयं किं कुर्मः अस्मिन् सप्ताहे गृहपाठरूपेण वयं तत्र क्रियापदकोष्टकमस्ति किल, क्रियापदकोष्टकं स्वीकुर्मः। ततः अट् राण्डम् 10 क्रियापदानि पेज् 1 तः 10 क्रियापदानि पेज् 2 तः स्वीकृत्य अत्र तु केवलं परस्मैपदी एव अस्ति, तदर्थमेव केवलं शत्रन्तरूपाणि एव भवन्ति, शानच् न भवति अत्र। तद् कुर्मः। शानच् निमित्तं वर्धते वर्तते शोभते राजते अथवा अस्माकं वयं इदानीं जानीमः कर्तरि प्रयोग रूपाणि जानीमः। गम्यते, गम्यते किं भवति? शानच् गम्यमानः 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 इति उदाहरणं। तत्र रामः कार्यालयं गच्छति। रामेण कार्यालयः गम्यते। इदानीं कार्यालयः गम्यते, गम्यते कार्यालयः गम्यते। इदानीं तत्र शानच् योजयामश्चेत् गम्यमानः कार्यालयः। उदाहरणं रामः गम्यमानं कार्यालयं न इच्छति। यत्र गन्तव्यं तं कार्यं न इच्छति सः। गम्यमानं कार्यालयं न इच्छति। तथा अस्तु वा? एकम् उदाहरणं तथा भवितुमर्हति। तत्र सो भवन्तः किं कुर्वन्तु, आत्मनेपदी क्रियापदानि न स्मरन्ति तत्र तदा किं कुर्वन्तु, परस्मैपदी अस्ति किल तस्यैव कर्तरि रूपं स्वीकुर्वन्तु, तत्र शानच् योजयन्तु, तावदेव। तेन अभ्यासः भवति। अस्तु? आम् अस्तु। तर्हि एवं कुर्मः। अस्मिन् सप्ताहे शत्रुविषये अवधानं दद्मः। शानच् अनन्तरं लेट्स् नाट् कन्फ्यूस् द टु। अस्मिन् सप्ताहे शत्रुविषये शत्रुप्रत्ययविषये एव अवधानं भवति। त्रिषु लिङ्गद्वये, पुल्लिङ्गे स्त्रीलिङ्गे, नपुंसकलिङ्गे न आवश्यकम्। अस्तु? इत्युक्ते पेज् 5 पेज् 6 ततः 20 क्रियापदानि स्वीकृत्य पुल्लिङ्गे रूपं स्त्रीलिङ्गे रूपं, परन्तु न केवलं प्रथमाविभक्तौ, सर्वासु विभक्तिषु। तत्र वाक्यं वदन्तु इति न वदामि, केवलं विशेषणं विशेष्यं वदन्तु। यथा गच्छन् बालकः, गच्छन्तं बालकं, गच्छता बालकेन, गच्छते बालकाय, गच्छतः बालकात्, गच्छतः बालकस्य, गच्छति बालके। तत् पर्याप्तम्। अस्तु वा? वाक्यं कुर्वन्तु इत्युक्ते तत्र you have to think little bit more. समयः भवति। भवन्तः किं कुर्वन्तु, केवलं विशेषणत्वेन योजयन्तु बालकः इति। तत्र एकवचने एव 7 विभक्तिषु रूपाणि। अस्तु वा? तथैव स्त्रीलिङ्गे अपि। तत्र किम् अभवत्, 10 प्रथम पेज् 5, 10 पेज् 6, 20 अभवत्। तत्र पुल्लिङ्गे स्त्रीलिङ्गे 20 × 2
40 plus saptasu vibhaktishu. So 20, 10, 10, 20 plus 2 times 2, 40 times 7. 280. परन्तु त्रिषु लिङ्गेषु त्रिषु वचनेषु No. एकवचने एकवचनमेव एकवचनं पर्याप्तं। प्रथमं तु एकवचने अहं किं वदामि सर्वदा, प्रथमम् एकवचनस्य रूपाणि सम्यक् अवगच्छन्तु, तस्य अभ्यासः भवतु, अनन्तरमेव अन्य वचनानां भवतु। एकरीत्या एकवचनस्य रूपाणि सम्यक् अवगच्छामश्चेत् अन्यानि रूपाणि आगच्छन्ति, तदर्थमेव सर्वदा एकवचने भवतु। अस्तु वा? सो 280 280 मा लिखन्तु, लिखन्ति चेत् समयः गच्छति। ओ I don't have time, I have to do that, I have to cook, I have to go to work, my dog wants me to take for walk, एवं कारणानि भवन्ति। परन्तु वदामः you can do any of those things plus वचनं, किल? सुलभम्। उदाहरणं, you are cooking, while cooking only you can say पठति, पठति, बालकः पठति, पठन् बालकः, पठन्तं बालकं, पठता बालकेन, पठते बालकाय, पठतः बालकात्, पठतः बालकस्य, पठति बालके। Or if you take a dog for a walk, गच्छति, शुनकः, गच्छन् शुनकः, गच्छन्तं शुनकं, गच्छता शुनकेन, गच्छते शुनकाय, गच्छतः शुनकात्, गच्छतः शुनकस्य, गच्छति शुनके। Or you go to work, then look at your manager, you don't like him, अथवा he is kind of scolding, निन्दति, स प्रबन्धकः, निन्दन् प्रबन्धकः, निन्दन्तं प्रबन्धकं, निन्दता प्रबन्धकेन, निन्दते प्रबन्धकाय, निन्दतः प्रबन्धकात्, निन्दतः प्रबन्धकस्य, निन्दति प्रबन्धके। Meaning that you don't have an excuse for not doing the homework. लेखनं भवति चेत् एक्स्क्यूज भवति, अयो समयः नास्ति, तत् करणीयम् एतत् करणीयम्। यदि वचनमिति भवति तद् यत्र कुत्रापि कर्तुं शक्नुवन्ति, आम् अथवा न? तदेव प्रथमं वचनम्। अस्तु, विरमामः, अत्रैव समयः जातः। मङ्गलश्लोकम् उक्त्वा देवशीष, सर्वे भवन्तु सुखिनः। आम्, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सम्यक्, उत्तमम्। अत्र स्थगयामि, अनन्तरं